श्रीशुक उवाच पितरा उपलब्धार्थौ विदित्वा पुरुषोत्तमः मा भूदिति निजां मायां तता न जनमोहिनीम् उवाच पितरावेत्य साग्रजः सात्वतर्षभः प्रश्रयावनतः प्रीणन्नम्बतातेति सादरम् नास्मत्तो युवयोस्तात नित्योत्कण्ठितयोरपि बाल्यपौगण्डकैशोराः पुत्राभ्यामगमन् क्वचित् न लब्धो दैवहतयोर्वासो नौ भवदन्तिके यां बालाः पितृगेहस्था विन्दन्ते लालितामुदम् सर्वार्थसम्भवो देहो जनितः पोषितो यतः न तयोर्याति निर्वेशं पित्रोर्मर्त्यः शतायुषा यस्तयोरात्मजः कल्प आत्मना च धनेन च वृत्तिन्न दद्यात्तं प्रेत्य स्वमांसं खादयन्ति हि मातरं पितरं वृद्धं भार्यां साध्वीं सुतं शिशुं गुरुं विप्रं प्रपन्नं च कल्पो बिभ्रच्छ्वसन्मृतः तन्नावकल्पयोः कंसान्नित्यमुद्विग्नचेत्सोः मोघमेते व्यतिक्रान्ता दिवसा वामनर्चतोः तत्क्षन्तुमर्हतस्तातमातर्नौ परतन्त्रयोः अकुर्वतोर्वां शुश्रूषां क्लिष्टयोर्दुर्हृदा भृशम् इति माया मनुष्यस्य हरेर्विश्वात्मनो गिरा मोहितावङ्कमारोप्य परिष्वज्यापतुर्मुदम् सिञ्चन्तावश्रुधाराभिस्नेहपाशेन संवृतौ न किञ्चिदूचतु राजन् बाष्पकण्ठौ विमोहितौ एवमाश्वास्य पितरौ भगवान् देवकीसुतः मातामहन्तुग्रसेनं यदूनामकरोन्नृपम् आह चास्मान् महाराज प्रजाः स्वाज्ञप्तुमर्हसि ययातिशापाद्यदुभिर्नासितव्यं नृपासने मयि भृत्य उपासीने भवतो विबुधादयः बलिं हरन्त्यवनताः किमुतान्ये नराधिपाः सर्वान् स्वज्ञातिसम्बन्धान् दिग्भ्यः कंसभयाद्गतान् यदुवृष्ण्यन्धकमधुदाशार्हकुकरार्हकान् सभाजितान् समाश्वास्य विदेशावासकर्षितान् न्यवासयत्स्वगेहेषु वित्तैः सन्तर्प्य विश्वसृक् कृष्णसङ्कर्षणभुजैर्गुप्ता लब्धमनोरथाः गेहेषु रेमिरे सिद्धाः कृष्णरामगतज्वराः वीक्षन्तो हरः प्रीता मुकुन्दवदनाम्बुजम् नित्यप्रमुदितं श्रीमत्सदयस्मितवीक्षणम् तत्र प्रवयसोऽप्यासन् युवानोतिबलौजसः पिबन्तोऽक्षैर्मुकुन्दस्य मुखाम्बुजसुधां मुहुः अथ नन्दं समासाद्य भगवान् देवकीसुतः सङ्कर्षणश्च राजेन्द्रपरिष्वज्येदमूचतुः पितर्युवाभ्यां स्निग्धाभ्यां पोषितौ लालितौ भृशम् पित्रोरभ्यधिका प्रीतिरात्मजेष्वात्मनोऽपि हि स पिता सा च जननीयौ पुष्णीतां स्वपुत्रवत् शिशून् बन्धुभिरुत्सृष्टानकल्पैः पोषरक्षणे यातयूयं व्रजन्तातवयं च स्नेहदुःखितान् ज्ञातीन्नो द्रष्टुमेष्यामो विधाय सुहृदां सुखम् एवं सान्त्वय्य भगवान्नन्दं सव्रजमच्युतः वासोऽलङ्कारकुप्याग्रैरर्हयामास सादरम् इत्युक्तस्तौ परिष्वज्य नन्दः प्रणयविह्वलः पूरयन्नश्रुभिर्नेत्रे सह गोपैर्व्रजं ययौ अथ शूरसुतो राजन्पुत्रयोः समकारयत् पुरोधसा ब्राह्मणैश्च यथावद्विजसंस्कृतिम् तेभ्यो दाद्दक्षिणाङ्गावो रुग्ममालाः स्वलङ्कृताः स्वलङ्कृतेभ्यः सम्पूज्य सवत्साः क्षौममालिनीः याः कृष्णरामजन्मर्क्षे मनोदत्ता महामतिः ताश्चाददादनुस्मृत्य कंसेन धर्मतो हृताः
ततश्च लब्धसंस्कारौ द्विजत्वं प्राप्य सुव्रतौ गर्गाद्यदुकुलाचार्याद्गायत्रं व्रतमास्थितौ प्रभवौ सर्वविद्यानां सर्वज्ञौ जगदीश्वरौ नान्यसिद्धामलं ज्ञानं गूहमानौ नरेहितैः अथो गुरुकुले वासमिच्छन्तावुपजग्मतुः काश्यं सान्दीपनिन्नाम अवन्तिपुरवासिनम् यथोपसाद्यतौ दान्तौ गुरौ वृत्तिमनिन्दिताम् ग्राहयन्तावुपेतौ स्म भक्त्या देवमिवादृतौ तयोर्द्विजवरस्तुष्टः शुद्धभावानुवृत्तिभिः प्रोवाच वेदानखिलान् साङ्गोपनिषदो गुरुः सरहस्यन् धनुर्वेदन् धर्मन्यायपथांस्तथा तथा चान्वीक्षिकीं विद्यां राजनीतिं च षड्विधाम् सर्वं तदमरश्रेष्ठौ सर्वविद्याप्रवर्तकौ सकृन्निगदमात्रेण तौ सञ्जगृहतुर्नृप अहोरात्रैश्चतुष्टया संयातौ तावतीः कलाः गुरुदक्षिणयाचार्यं छन्दयामास तुर्नृप द्विजस्तयोस्तं महिमानमद्भुतं संलक्ष्य राजन्नतिमानुषीं मतिम् सम्मन्त्यपत्न्या समहार्णवे मृतं बालं प्रभासे वरयां बभूवः तथेत्यथारुह्य महारथौ रथं प्रभासमासाद्य दुरन्तविक्रमौ वेलामुपव्रज्य निषीदतुः क्षणं सिन्धुर्विदित्वार्हणमाहरत्तयोः तमाह भगवानाशु गुरुपुत्रः प्रदीयताम् योऽसा विहत्वयाग्रस्तो बालको महतोर्मिणा तमाह वरुणो देवो विनयावनतस्थितः न चाहार्षमहं देवदैत्यः पञ्चजनो हरत् अन्तर्जलचरः कृष्णशङ्खरूपधरोऽसुरः जलमाविश्य तं हत्वा गृह्यतामित्युवाच सः ततः स जलमाविश्य हत्वान्तर्जलवासिनम् विदार्य जठरन्तस्य नापश्यदुदरेर्भकम् तदङ्गप्रभवं शङ्खमादाय रथमागमत् ततः संयमनीन्नाम यमस्य दयितां पुरीम् गत्वा जनार्दनः शङ्खं प्रदद्मौ सहलायुधः शङ्खनिर्ह्रादमाकर्ण्य प्रजा संयमनो यमः तयोः सपर्यां महतीं चक्रे भक्त्युपबृंहितः उवाचावनतः कृष्णं सर्वभूताशयालयम् लीलामनुष्य हे विष्णो युवयोः करवामकिम् इत्युक्तस्तेन देवेशो देवकीनन्दनोऽब्रवीत् श्रीभगवानुवाच गुरुपुत्रमिहानीतन्निजकर्मनिबन्धनम् आनयस्व महाराजमच्छासनपुरस्कृतः तथेति तेनोपनीतं गुरुपुत्रं यदूत्तमौ दत्त्वा स्वगुरवे भूयो वृणीष्वेति तमूचतुः ततः प्रीतमना राजन्निदं वचनमब्रवीत् सान्दीपनिर्महाभागो रामकृष्णावरिन्दमौ सम्यक् सम्पादिता वत्सौ भवद्भ्यां गुरुनिष्क्रिया को नु युष्मद्विधगुरोः कामानामवशिष्यते गच्छतं स्वगृहं वीरौ कीर्तिर्वामस्तु पावनी गुरुणैव मनुज्ञातौ रथेनानिलरंहसा आयातौ स्वपुरन्तातपर्जन्यनिनदेन वै समनन्दन् प्रजाः सर्वा दृष्ट्वा रामजनार्दनौ अपश्यन्त्यो बह्वः निनष्टलब्धधना इव श्रीशुक उवाच वृष्णीनां प्रवरो मन्त्री कृष्णस्य दयितः सखा शिष्यो बृहस्पतेः साक्षादुद्धवो बुद्धिसत्तमः तमाह भगवान् प्रेष्ठं भक्तमेकान्तिनं क्वचित् गृहीत्वा पाणिना पाणिं प्रपन्नार्तिहरो हरिः गच्छोद्धवव्रजं सौम्यपित्रोर्नः प्रीतिमावह गोपीनां मद्वियोगाधिं मत्सन्देशैर्विमोचय
तामन्मनस्का मत्प्राणा मदर्थे त्यक्तदैहिकाः मामेव दयितं प्रेष्ठमात्मानं मनसा गताः ये त्यक्तलोकधर्माश्च मदर्थे तान् बिभर्म्यहम् मयि ताः प्रेयसां प्रेष्ठे दूरस्थे गोकुलस्त्रियः स्मरन्त्यङ्गविमुह्यन्ति विरहौत्कण्ठ्यविक्लवाः धारयन्त्यतिकृच्छ्रेण प्रायः प्राणान् कथञ्चन प्रत्यागमनसन्देशैर्वक्तव्या मे मदात्मिकाः इत्युक्त उद्धवो राजन् सन्देशान् भर्तुरादृतः आदाय रथमारुह्य प्रययौ नन्दगोकुलम् प्राप्तो नन्दव्रजं श्रीमान् निम्लोचति विभावसौ छन्नयानः प्रविशतां पशूनां खुररेणुभिः वासितार्थे नियुध्यद्भिर्नादितं शुष्मिभिर्वृषैः धावन्तीभिश्च वास्राभिरूधो भारेण वत्सकान् इतस्ततो विलङ्घद्भिर्गोवत्सैर्मण्डितं सितैः गोदोहशब्दाभिरवैर्वेणूनान्निस्वनेन च गायन्तीभिश्च कर्माणि शुभानि बलकृष्णयोः स्वलङ्कृताभिर्गोपीभिर्गोपैश्च सुविराजितम् अग्न्यर्कातिथिगोविप्रपितृदेवार्चनान्वितैः धूपदीपैश्च माल्यैश्च गोपावासैर्मनोरमम् सर्वतः पुष्पितवनं द्विजालिकुलनादितम् हंसकारण्डवाकीर्णैः पद्मषण्डैश्च मण्डितम् तमागतं समालोक्य कृष्णस्यानुचरं प्रियम् नन्दः प्रीतः परिष्वज्य वासुदेवधियार्चयत् भोजितं परमान्नेन संविष्टं कशिपौ सुखम् गतश्रमं पर्यपृच्छत्पादसंवाहनादिभिः नन्द उवाच कच्चिदङ्गमहाभागसखा नः शूरनन्दनः आस्ते कुशल्यपत्याद्यैर्युक्तो मुक्तः सुहृद्रुतः दिष्ट्या कंसो हतः पापः सानुगस्वेन पाप्मना साधूनां धर्मशीलानां यदूनां द्वेष्टि यः सदा अपि स्मरति नः कृष्णो मातरः सुहृदः सखीन् गोपान् व्रजञ्चात्मनाथं गावो वृन्दावनं गिरिम् अप्यायास्यति गोविन्दः स्वजनान् सकृदीक्षितुम् तर्हि द्रक्ष्याम तद्वक्त्रं सुनसं सुस्मिते क्षणम् दावाग्नेर्वातवर्षाच्च वृषात् सर्पाच्च रक्षिताः दुरत्ययेभ्यो मृत्युभ्यः कृष्णेन सुमहात्मना स्मरतां कृष्णवीर्याणि लीलापाङ्गनिरीक्षणम् हसितं भाषितं चाङ्गसर्वा नः शिथिलाः क्रियाः सरिच्छैलवनोद्देशान् मुकुन्दपदभूषितान् आक्रीडानीक्षमाणानां मनो याति तदात्मताम् मन्ये कृष्णं च रामं च प्राप्ता विहसुरोत्तमौ सुराणां महतेऽर्थाय गर्गस्य वचनं यथा कंसन्नागायुतबलं मल्लौ गजपतिं तथा अवधीत्तान् लीलयैव पशूनिव मृगाधिपः तालत्रयं महासारं धनुर्यष्टिमिवेभराट् बभञ्जैकेन हस्तेन सप्ताहमदधाद्गिरिम् प्रलम्बो धेनुकोरिष्टस्तृणावर्तो बकादयः दैत्याः सुरासुरजितो हता येनेह लीलया श्रीशुक उवाच इति संस्मृत्य नन्दः कृष्णानुरक्तधीः अश्रुकण्ठो भवत्तूष्णीं प्रेमप्रसरविह्वलः यशोदा वर्ण्यमानानि पुत्रस्य चरितानि च शृण्वन्त्यश्रोण्यवास्राक्षीत् स्नेहश्रुतपयोधरा तयोरित्थं भगवति कृष्णे नन्दयशोदयोः वीक्ष्यानुरागं परमन्नन्दमाहोद्धवो मुदा धव उवाच युवां श्लाघ्यतमौ नूनं देहिनामिह मानद नारायणेऽखिलगुरौ यत्कृतामतिरीदृशी
एतौ हि विश्वस्य च बीजयोनी रामो मुकुन्दः पुरुषः प्रधानम् अन्वीयभूतेषु विलक्षणेषु विज्ञाय चेशात इमौ पुराणौ यस्मिन् जनः प्राणवियोगकाले क्षणं समावेश्य मनो विशुद्धम् निगृह्य कर्माशयमाशु याति परां गतिं ब्रह्ममयोर्कवर्णः तस्मिन् भवन्तावखिलात्मयोनौ नारायणे कारणमर्त्यमूर्तौ भावं व्यधत्तान्नितरां महात्मं किं वावशिष्टं युवयोः सुकृत्यम् आगमिष्यत्यदीर्घेण कालेन व्रजमच्युतः प्रियं विधास्यते पित्रोर्भगवान् सात्वतां पतिः हत्वाङ्कं संरङ्गमध्ये प्रतीपं सर्वसात्वताम् यदा हवः समागम्य कृष्णः सत्यं करोति तत् मा खिद्येतां महाभागौ द्रक्ष्यथः कृष्णमन्तिके अन्तर्हृदि स भूतानामास्ते ज्योतिरिवैधसी न ह्यस्यातिप्रियः कश्चिन्नाप्रियो वास्त्यमानिनः नोत्तमो नाधमो वापि समानस्य समोऽपि वा न माता न पिता तस्य न भार्या न सुतादयः नात्मीयो न परश्चास्य न देहो जन्मकर्म वा लोकेस्य जन्मकर्माणि सदसन्मिश्रयोनिषु क्रीडार्थं सोऽपि साधूनां परित्राणाय कल्पते सत्वं रजस्तम इति भजते निर्गुणो महान् क्रीडन्ननीहोऽनुगुणैः सृजत्यवतिहन्त्यजः युवयोरेव नैवायमात्मजो भगवान् हरिः सर्वेषामात्मजो ह्यात्मा पिता माता स ईश्वरः दृष्टं श्रुतं भूतभवद्भविष्यत् स्थास्नु चरिष्णुमहदल्पकञ्च विनाच्युताद्वस्तुतया न चान्यत् स एव सर्वं परमार्थरूपः। श्रीशुक उवाच एवं निशासा ब्रुवतोर्व्यतीतानन्दस्य कृष्णानुचरस्य राजन् गोप्यः समुत्थाय निरूप्य दीपान् वास्तून् समभ्यर्च्य दधीन्यमन्थन् तादीपदीप्तैर्मणिभिर्विरेजूरज्ज्वाविकर्षच्चलकङ्कणस्रजः चलन्नितम्बस्तनहारकुण्डलत्विषत्कपोलारुणकुङ्कुमाननाः उद्गायतीनामरविन्दलोचनं व्रजाङ्गनानां दिवमस्पृशध्वनिः दध्नश्च निर्मन्थनशब्दमिश्रितो निरस्यते येन दिशाममङ्गलम् भगवत्युदिते सूर्ये व्रजद्वारिव्रजौकसः दृष्ट्वा रथं शातकौम्भं कस्यायमिति चाब्रुवन् अक्रूर आगतः किं वा यः कंसस्यार्थसाधकः येन नीतो मधुपुरीं कृष्णः कमललोचनः किं साधयिष्यत्यस्माभिर्भर्तुः प्रेतस्य निष्कृतिम् इति स्त्रीणां वदन्तीनामुद्धवोगात् कृतान्हिकः। श्रीशुक उवाच तं वीक्ष्य कृष्णानुचरं व्रजस्त्रियः प्रलम्बबाहुन्नवकञ्जलोचनम् पीताम्बरं पुष्करमालिनं लसन्मुखारविन्दं परिमृष्टकुण्डलम् सुविस्मिताः कोऽयमतीव दर्शनः कुतश्च कस्याच्युतवेषभूषणः इति स्म सर्वाः परिवव्रुरुत्सुकास्तमुत्तमश्लोकपदाम्बुजाश्रयम् तं प्रश्रयेणावनताः सुसत्कृतं सव्रीडहासे क्षणसूनृतादिभिः रहस्यपृच्छन् परिविष्टमासने विज्ञाय सन्देशहरं रमापतेः गोप्यवूचुः जानीमस्त्वां यदुपतेः पार्षदार्यमनुव्रतम् भर्त्रेह प्रेषितः पित्रोर्भवान् प्रियचिकीर्षया अन्यथा गोव्रजे तस्य स्मरणीयन्न चक्ष्महे स्नेहानुबन्धो बन्धूनां मुनेरपि सुदुस्त्यजः अन्येष्वर्थकृता मैत्री यावदर्थविडम्बना पुंभिस्त्रीषु कृता यद्वत्सुमनस्विव षट्पदैः निस्वन्त्यजन्ति गणिका अकल्पन् नृपतिं प्रजाः अधीतविद्या आचार्यमृत्विजो दत्तदक्षिणम् खगावीतफलं वृक्षं भुक्त्वा चातिथयो गृहम्
दग्धं मृगास्तथारण्यञ्जारो भुक्त्वा परस्त्रियम्। श्रीशुक उवाच ददर्श गोपीर्गोविन्दमनो वाग्देहचेष्टितैः कृष्णदूतो व्रजं प्राप्त उद्धवस्त्यक्तलौकिकाः गायन्त्यः प्रियकर्माणि रुदन्त्यश्च गतः ह्रियः तस्य संस्मृत्य संस्मृत्य यानि कैशोरबाल्ययोः काचिन्मधुकरं दृष्ट्वा ध्यायन्ती कृष्णसङ्गमम् प्रियप्रस्थापितं दूतं कल्पयित्वेदमब्रवीत्। गोप्युवाच मधुपकितव बन्धो मा स्पृशास्मान् सपत्न्याः कुचविलुलितमाला कुङ्कुमश्मश्रुभिस्त्वं वहतु मधुपतिस्तन्मानिनीनां प्रसादं यदु सदसि विडम्ब्यं यस्य दूतस्त्वमीदृक्। सकृतधरसुधां स्वां मोहिनीं पाययित्वा सुमनस इव सद्यः कस्त्यजेन्मां भवादृक्। परिचरति कथं तत्पद्मकिञ्जल्कपादमपि बत हृतचित्ता उत्तमश्लोकजल्पैः किमिह बहुषडङ्घ्रे गायसि त्वं यदूनामधिपतिमगृहाणामग्रतो नः पुराणम्। विजयसखसखीनां गायतान् तत्प्रसङ्गक्षपितकुचरुजस्ते कल्पयन्तीष्टमिष्टाः दिवि भुवि चरसायाङ्का स्त्रियस्तद्दुरापाः कपटरुचिरहासभ्रूविजृम्भस्य याः स्युः चरणरज उपास्ते यस्य भूतिर्वयङ्का अपि च कृपणपक्षे उत्तमश्लोकशब्दः। विसृज शिरसि पादं वेद्म्यहं चाटुकारैरलमनुनयसारैर्याहि दौत्ये मुकुन्दम् स्वकृत इह विसृष्टापत्यपत्याप्तलोका व्यसृजदकृतचेताः किन्नु सन्धेयमस्मिन्। मृगयुरिव कपीन्द्रं विव्यधेयः किरातस्त्रियमकृतविरूपां स्त्रीजितः कामयानाम् बलिमपि बिलवासं वेदविद्वर्गवन्द्यस्तदलमसितसख्यैर्दुस्त्यजस्तत्कथार्थः। यदनुचरितलीलाकर्णपीयूषविप्रुट्सकृदनविधूतद्वन्द्वधर्मा विनष्टाः सपदि गृहकुटुम्बं दीनमुत्सृज्य दीना बहव इह विहङ्गा भैक्षचर्याञ्चरन्ति। वयमृतमिव जिह्मं व्याहृतं श्रद्धधानाः कुलिकऋतमिवाज्ञाः कृष्णवध्वो हरिण्यः ददृशिमसकृदे तत्तन्नखस्पर्शतीव्रस्तनरुजपरमार्तिं भण्यतामस्य वार्ता। प्रियसख पुनरागाः प्रेयसा प्रेषितस्त्वं वरय किमनुरुन्धे माननीयोऽसि मेऽङ्ग। नयसि कथमिहास्मान् दुस्त्यजं बन्धुपार्श्वं सततमुरसि सौम्यः श्रीवधूः साकमास्ते। अपि बत मधुपुर्या मार्यपुत्रोऽधुनास्ते स्मरति स पितृगेहं सौम्यबन्धूंश्च गोपान्। क्वचिदपि स कथन्नः किङ्करीणां गृहीतो भुजमगुरुसुगन्धं मूर्ध्न्यधास्यत्कदा नु। श्रीशुक उवाच अथोद्धवो निशम्यैवं कृष्णदर्शनलालसाः सान्त्वयन् प्रियसन्देशैर्गोपीरिदमभाषत। अहो यूयं स्म पूर्णार्था भवत्यो लोकपूजिताः वासुदेवे भगवति यासामित्यर्पिता मतिः। दानव्रततपोः मजपस्वाध्यायसंयमैः श्रेयो विधिभिरन्यैश्च कृष्णे भक्तिर्हि साध्यते। भगवत्युत्तमश्लोके भवतीभिरनुत्तमा भक्तिः प्रवर्तिता दिष्ट्या मुनीनामपि दुर्लभा। दिष्ट्या पुत्रान् पतीन् देहान् स्वजनान् भवनानि च हित्वा वृणीत यूयं यत्कृष्णाख्यं पुरुषं परम्। सर्वात्मभावोऽधिगतो भवतीनामधोक्षजे विरहेण महाभागा महान्वोऽनुग्रहः कृतः। श्रूयतां प्रियसन्देशो भवतीनां सुखावहः यमादायागतो भद्रा अहं भर्तुर्हि किङ्करः। श्रीभगवत्सन्देशः भवतीनां वियोगो मे न हि सर्वात्मना क्वचित् यथा भूतानि भूतेषु खं वायुवग्निर्जलं मही। यथाहं च मनः प्राणभूतेन्द्रियगुणाश्रयः
आत्मन्येवात्मनात्मानं सृजेऽहन्यनुपालये आत्ममायानुभावेन भूतेन्द्रियगुणात्मना आत्मा ज्ञानमयः शुद्धो व्यतिरिक्तो गुणान्वयः सुषुप्तिस्वप्नजाग्रद्भिर्मायावृत्तिभिरीयते एतदन्तः समाम्नायो योगः साङ्ख्यं मनीषिणाम् त्यागस्तपोदमः सत्यं समुद्रान्ता इवापगाः यत्त्वहं भवतीनां वै दूरे वर्त्यपि यो दृशाम् मनसः सन्निकर्षार्थं मदनुध्यानकाम्यया यथा दूरचरे प्रेष्ठे मन आविश्य वर्तते स्त्रीणां च न तथा चेतः सन्निकृष्टे क्षगोचरे मय्यावेश्य मनः कृत्स्नं विमुक्ताशेषवृत्तियत् अनुस्मरन्त्यो मान्नित्यमचिरान्मामुपेष्यथ यन्मया क्रीडिता रात्रिर्वनेऽस्मिन् व्रज आस्थिताः अलब्धरासकल्याण्यः आपुर्मां मद्विचिन्तया। श्रीशुक उवाच एवं प्रियतमादेशमाकर्ण्यव्रजयोषितः ता ऊचुरुद्धवं प्रीतास्तत्सन्देशागतस्मृतीः गोप्यवूचुः दिष्ट्या हितो हतः कंसो यदूनां सानुगोघकृत् दिष्ट्याप्तैर्लब्धसर्वार्थैः कुशल्यास्तेच्युतोऽधुना कच्चिद्गदाग्रजः सौम्यकरोति पुरयोषिताम् प्रीतिं सुस्निग्धसव्रीडहासोदारेक्षणैर्जितः कथं रतिविशेषज्ञः प्रियश्च पुरयोषिताम् नानुबध्येत तद्वाक्यैर्विभ्रमैश्चानुभाजितः अपि स्मरति नः साधो गोविन्दः प्रस्तुते क्वचित् गोष्ठीमध्ये पुरस्त्रीणां ग्राम्यस्वैरकथान्तरे ताः किन्निशा स्मरति यासु तदा प्रियाभिर्वृन्दावने कुमुदकुन्दशशाङ्करं ये रेमे क्वणच्चरणनूपुररासगोष्ठ्यामस्माभिरीडितमनोज्ञकथः कदाचित् अप्येष्यतीह दाशार्हस्तप्तं स्वकृतया शुचा सञ्जीवयन् व्रजङ्गात्रैर्यथेन्द्रो वनमम्बुदैः कस्मात् कृष्ण इहायाति प्राप्तराज्यो हताहितः विहृत्य नगरस्त्रीभिः प्रीतः सर्वसुहृद्रुतः किमस्माभिर्वनौकोभिरन्याभिर्वा महात्मनः श्रीपतेराप्तकामस्य क्रियेतार्थः कृतात्मनः परं सुखं हि नैराश्यं स्वैरिण्यप्याह पिङ्गला तज्जानतीनान्नः कृष्णे तथाप्याशा दुरत्यया क उत्सहेत सन्त्यक्तुमुत्तमश्लोकसंविदम् अनिच्छतोऽपि यस्य श्रीरङ्गान्नच्यवते क्वचित् सरिच्छैलवनोद्देशा गावो वेणुरवा इमे सङ्कर्षणसहायेन कृष्णेनाक्रीडिताः प्रभो पुनः पुनः स्मारयन्ति नन्दगोपसुतं बत श्रीनिकेते तत्पदके विस्मर्तुं नैव शक्नुमः गत्या ललितयोदारहासलीलावलोकनैः माध्व्या गिराहृतधियः कथं तद्विस्मरामहे हे नाथ हे रमानाथ व्रजनाथार्तिनाशना मग्नमुद्धर गोविन्द गोकुलं वृजिनार्णवात्। श्रीशुक उवाच ततस्ताः कृष्णसन्देशैर्व्यपेतविरहामयाः उद्धवं पूजयाञ्चक्रुर्ज्ञात्वा स्निग्धमधोक्षजे उवास कतिचिन्मासान् गोपीनां विनुदन् शुचः कृष्णलीलाकथा गायन् रमयामास गोकुलम् यावन्त्यहानिनन्दस्य व्रजे वात्सीत् स उद्धवः व्रजौकसाङ्क्षणप्रायाण्यासन् कृष्णस्य वार्तया सरिद्वनगिरिद्रोणीर्वीक्षन् कुसुमितान् द्रुमान् कृष्णं संस्मारयन् रेमे हरिदासो व्रजौकसाम् दृष्ट्वैव मादिगोपीनां कृष्णावेशात्मविक्लवम् उद्धवः परमप्रीतस्तानमस्यन्निदं जगौ। उद्धव उवाच
एताः परन्तनुभृतां भुवि गोपवध्वो गोविन्द एवमखिलात्मनिरूढभावाः वाञ्छन्ति यद्भवधियो मुनयो वयं च किं ब्रह्मजन्मभिरनन्तकथा न यत्र क्वेमा स्त्रियो वनचरा व्यभिचारशीलाः कृष्णे क्व चैष परमात्मनिरूढभावः नन्वीश्वरोऽनुभजतो विदुषोऽपि साक्षाच्छ्रेयस्तनोत्यगदराज इवोपयुक्तः नायं श्रियो ननु नितान्तरतेः प्रसादस्वर्योषिताञ्चललिताङ्गरुचाङ्कुतोऽन्याः रासोत्सवेस्य भुजदण्डगृहीतकण्ठलब्धाशिषां य उदगाद्व्रजवल्लवीनाम् आसामहो चरणरेणुजुषामहं स्यां वृन्दावने किमपि गुल्मलतौषधीनाम् या दुस्त्यजं स्वजनमार्यपथं च हित्वा भेजुर्मुकुन्दपदवीं श्रुतिभिर्विमृग्याम् या वै श्रियार्चितमजादिभिराप्तकामैर्योगेश्वरैरपि यदात्मनिरासगोष्ठ्याम् कृष्णस्य तद्भगवतश्चरणारविन्दन्यस्य स्तनेषु विजहुः परिरभ्यतापम् वन्दे नन्दव्रजस्त्रीणां पादरेणुमभीक्ष्णशः यासां हरिकथोद्गीतं पुनाति भुवनत्रयम्। श्रीशुक उवाच अथ गोपीरनुज्ञाप्य यशोदानन्दमेव च गोपानामन्त्र्यदाशार्हो यास्यन्नारुरुहे रथम् तन्निर्गतं समासाद्य नानोपायनपाणयः नन्दादयोऽनुरागेण प्रावोचन्नश्रुलोचनाः मनसो वृत्तयो न स्युः कृष्णपादाम्बुजाश्रयाः वाचोऽभिधायिनीर्नाम्नां कायस्तत्प्रवणादिषु कर्मभिर्भ्राम्यमाणानां यत्र क्वापीश्वरेच्छया मङ्गलाचरितैर्दानैरतिर्नः कृष्ण ईश्वरे एवं सभाजितो गोपैः कृष्णभक्त्या नराधिप उद्धवः पुनरागच्छन्मधुरां कृष्णपालिताम् कृष्णाय प्रणिपत्याह भक्त्युद्रेकं व्रजौकसाम् वासुदेवाय रामाय राज्ञे चोपायनान्यदात्। श्रीशुक उवाच अथ विज्ञाय भगवान् सर्वात्मा सर्वदर्शनः सैरन्ध्राः कामतप्तायाः प्रीतिं यच्छन् गृहं ययौ महार्होपस्करोपेतं कामोपायोपबृंहितम् मुक्तादामपताकाभिर्वितानशयनासनैः धूपैः सुरभिर्दीपैस्त्रगन्धैरपि मण्डितम् गृहन्तमायान्तमवेक्ष्य सासनात् सद्यः समुत्थाय हि जातसम्भ्रमा यथोपसङ्गम्य सखीभिरच्युतं सभाजयामास सदासनादिभिः तथोद्धवः साधुतयाभिपूजितोऽन्यशीददुर्व्यामभिमृश्य चासनम् कृष्णोऽपि दान्तं शयनं महाधनं विवेश लोकाचरितान्यनुव्रतः सामज्जनालेपदुकूलभूषणस्त्रगन्धताम्बूलसुधासवादिभिः प्रसाधितात्मोपससारमाधवं सव्रीडलीलोत्स्मितविभ्रमेक्षितैः आहूय कान्तान्नवसङ्गवह्र्या विशङ्कितां कङ्कणभूषिते करे प्रगृह्य शय्यामधिवेश्य रामया रेमेऽनुलेपार्पणपुण्यलेशया सानङ्गतप्तकुचयोरुरसस्तथाक्ष्णोर्जिघ्रन्त्यनन्तचरणे नरुजो मृजन्ती दोर्भ्यां स्तनान्तरगतं परिरभ्यकान्तमानन्दमूर्तिमजहादतिदीर्घतापम् सैवं कैवल्यनाथं तं प्राप्य दुष्प्रापमीश्वरम् अङ्गरागार्पणेनाहो दुर्भगेदमयाचत आहोष्यतामिह प्रेष्ठदिनानि कतिचिन्मया रमस्वनोत्सहो त्यक्तुं सङ्गन्तेऽम्बुरुहे क्षणा तस्यैकामवरं दत्त्वा मानयित्वा च मानदः सहोद्धवेन सर्वेशः स्वधामागमदृद्धिमत् दुराराध्यं समाराध्य विष्णुं सर्वेश्वरेश्वरम् यो वृणीते मनोग्राह्यमसत्वात् कुमनीष्यसौ
अक्रूरभवनं कृष्णः सह रामोद्धवः प्रभुः किञ्चिच्चिकीर्षन् सप्रागादक्रूरप्रियकाम्यया सतान्नरवरश्रेष्ठानाराद्वीक्ष्य स्वबान्धवान् प्रत्युत्थाय प्रमुदितः परिष्वज्याभ्यनन्दत ननाम कृष्णं रामं च सतैरप्यभिवादितः पूजयामास विधिवत्कृतासनपरिग्रहान् पादावने जनीरापोद्धारयन् शिरसा नृप अर्हणेनाम्बरैर्दिव्यैर्गन्धस्रग्भूषणोत्तमैः अर्चित्वा शिरसा नम्य पादावङ्कगतौ मृजन् प्रश्रयावनतो क्रूरः कृष्णरामावभाषत दिष्ट्या पापो हतः कंसः सानुगः पावितङ्कुलम् भवद्भ्यामुद्धृतं कृच्छ्राद्दुरन्ताच्च समेधितम् युवां प्रधानपुरुषौ जगद्धेतु जगन्मयौ भवद्भ्यान्न विना किञ्चित् परमस्ति न चापरम् आत्मसृष्टमिदं विश्वमन्वावेश्य स्वशक्तिभिः ईयते बहुधा ब्रह्मन् श्रुतिप्रत्यक्षगोचरः यथा हि भूतेषु चराचरेषु मह्यादयो योनिषु भान्ति नानाम् एवं भवान् केवल आत्मयोनिष्वात्मात्मतन्त्रो बहुधा विभाति सृजस्यथोलुम्पसि पासि विश्वं रजस्तमः सत्त्वगुणैः स्वशक्तिभिः न बध्यसे त्वं गुणकर्मभिर्वा ज्ञानात्मनस्ते क्वचनैव हेतुः देहाद्युपाधेरनिरूपितत्वाद्भवो हि साक्षान्न चिदात्मनः स्यात् अतो न बन्धस्तव नैव मोक्षस्यातान्निकामस्त्वयि नो विवेकः त्वयोदितो यं जगतो हिताय यदा यदा वेदपथः पुराणः बाध्येत पाखण्डपथैरसद्भिस्तदा भवान् सत्त्वगुणं बिभर्ति सत्त्वं प्रबोध्य वसुदेवगृहेऽवतीर्णः स्वांशेन भारमपनेतुमिहासि भूमेः अक्षौहिणी शतवधेन सुरेतराणां राज्ञाममुष्य च कुलस्य यशो वितन्वन् अद्येष नो वसतयः खलु भूरिभागा यत्सर्वदे पितृभूतनृदेवमूर्तिः यत्पादशौचसलिलं त्रिजगत्पुनाति सत्त्वं जगद्गुरुरधोक्षजयाः प्रविष्टः कः पण्डितस्त्वदपरं शरणं समीयाद्भक्तप्रिया धृतगिरः सुहृदः कृतज्ञात् सर्वान् ददाति सुहृदो भजतोऽभिकामानात्मानमप्युपचयापचयौ न यस्य दिष्ट्या जनार्दन भवानिह नः प्रतीतो योगेश्वरैरपि दुरापगतिः सुरेशैः छिन्ध्याशुनः सुतकलत्रधनाप्तगेहदेहाभिमोहरशनां भवदीयमायाम् इत्यर्थितः संस्तुतश्च भक्तेन भगवान् हरिः अक्रूरं सस्मितं प्राहगीर्भिः सम्मोहयन्निव श्रीभगवानुवाच त्वन्नो गुरुः पितृव्यश्च श्लाघ्यो बन्धुश्च नित्यदा वयं तु रक्ष्याः पोष्याश्च अनुकम्प्याः प्रजाहिवः भवद्विधा महाभागा निषेव्या अर्हसत्तमाः श्रेयस्कामैर्नृभिर्नित्यं देवाः स्वार्था न साधवः न ह्यं मयानि तीर्थानि न देवा मृच्छिलामयाः ते पुनन्त्युरुकालेन दर्शनादेव साधवः स भवान् सुहृदां वै न श्रेयान् श्रेयश्चिकीर्षया जिज्ञासार्थं पाण्डवानां गच्छस्व गजसाह्वयम् पितर्युपरते बालाः सह मात्रा सुदुःखिताः आनीता स्वपुरं राज्ञा वसन्त इति शुश्रुमा तेषु राजाम्बिकापुत्रो भ्रातृपुत्रेषु दीनधीः समो न वर्तते नूनं दुष्पुत्रवशगोऽन्धदृक् गच्छ जानीहि तद्वृत्तमधुना साध्वसाधु वा विज्ञाय तद्विधास्यामो यथाशं सुहृदां भवेत् इत्यक्रूरं समादिश्य भगवान् हरिरीश्वरः सङ्कर्षणोद्धवाभ्यां वै ततः स्वभवनं ययौ श्रीशुक उवाच
स गत्वा हस्तिनपुरं पौरवेन्द्रयशोऽङ्कितम् ददर्श तत्राम्बिकेयं स भीष्मं विदुरं पृथाम् सह पुत्रं च बाह्लीकं भारद्वाजं स गौतमम् कर्णं सुयोधनं द्रौणिं पाण्डवान् सुहृदोपरान् यथा वदुपसंगम्य बन्धुभिर्गान्धिनीसुतः सम्पृष्टस्तैः सुहृद्वार्तां स्वयं चापृच्छदव्ययम् उवास कतिचिन्मासान् राज्ञो वृत्तविवित्सया दुष्प्रज्ञस्याल्पसारस्य खलच्छन्दानुवर्तिनः तेज ओजो बलं वीर्यं प्रश्रयादींश्च सद्गुणान् प्रजानुरागं पार्थेषु न सहद्भिश्चिकीर्षितम् कृतं च धार्तराष्ट्रैर्यद्गरदानाद्यकौशलम् आचख्यौ सर्वमेतस्मै पृथा विदुरयेव च पृथा तु भ्रातरं प्राप्तमक्रूरमुपसृत्य तम् उवाच जन्मनिलयं स्मरन्त्यश्रुकुलेक्षणा अपि स्मरन्ति नः सौम्यपितरौ भ्रातरश्च मे भगिन्यो भ्रातृपुत्राश्च जामयः सख्य एव च भ्रात्रीयो भगवान् कृष्णः शरण्यो भक्तवत्सलः पैतृष्वश्रीयान् स्मरति रामश्चाम्बुरुहे क्षणः सपत्नमध्ये शोचन्तीं वृकाणां हरिणीमिव सान्त्वयिष्यति मां वाक्यैः पितृहीनांश्च बालकान् कृष्ण कृष्ण महायोगिन् सर्वात्मन् विश्वपालक प्रपन्नां पाहि गोविन्द शिशुभिश्चावसीदतीम् नान्यत्तव पदाम्भोजात् पश्यामि शरणं नृणाम् बिभ्यतां मृत्युसंसारादीश्वरस्यापवर्गिकात् नमः कृष्णाय शुद्धाय ब्रह्मणे परमात्मने योगेश्वराय योगाय त्वामहं शरणं गता इत्यनुस्मृत्य स्वजनं कृष्णं च जगदीश्वरं प्रारुदद्दुःखिता राजन् भवतां प्रपितामही समदुःखसुखो क्रूरो विदुरश्च महायशाः सान्त्वयामास तुः कुन्तीं तत्पुत्रोत्पत्तिहेतुभिः यास्यन् राजानमभ्येत्य विषमं पुत्रलालसम् प्रावदत्सुहृदां मध्ये बन्धुभिः सौहृदोदितम् अक्रूर उवाच भो भो वैचित्रवीर्यत्वं कुरूणां कीर्तिवर्धन भ्रातर्युपरते पाण्डौ बन्धूनां सममास्थितः धर्मेण पालयन्नुर्वीं प्रजाशीलेन रञ्जयन् वर्तमानः समस्वेषु श्रेयः कीर्तिमवाप्स्यसि अन्यथा त्वाचरल्लोके गर्हितो यास्यसे तमः तस्मात् समस्त्वं वर्तस्व पाण्डवेष्वात्मजेषु च नेह चात्यन्तसंवासः कस्यचित् केनचित् सह राजन् स्वेनापि देहेन किमुजायात्मजादिभिः एकः प्रसूयते जन्तुरेक एव प्रलीयते एकोऽनुभुक्ते सुकृतमेक एव च दुष्कृतम् अधर्मोपचितं वित्तं हरन्त्यन्येऽल्पचेतसः सम्भोजनीयापदेशैर्जलानीव जलौकसः पुष्णाति यानधर्मेण स्वबुद्ध्या तमपण्डितम् अन्ते कृतार्था हिन्वन्ति प्राणारायः सुतादयः स्वयं किल्बिषमादाय तैस्त्यक्तो नार्थकोविदः असिद्धार्थो विशत्यन्धं स्वधर्मविमुखस्तमः तस्माल्लोकमिमं राजन् स्वप्नमायामनोरथम् सम्भजन्नात्मनात्मानं समशान्तो भव प्रभो धृतराष्ट्र उवाच यथा वदति कल्याणीं वाचन्दानपते भवान् तथा न यानतृप्यामि मर्त्यः प्राप्य यथामृतम् तथापि सूनृता सौम्य हृदि न स्थीयते जले पुत्रानुरागविषमे विद्युत्सौदामनी यथा ईश्वरस्य विधिं को नु विधुनोत्यन्यथा पुमान्
भूमेर्भारावताराय योऽवतीर्णो यदोः कुले यो दुर्विमर्शपथया निजमाययेदं सृष्ट्वा गुणान् विभजते तदनुप्रविष्टः तस्मै नमो दुरवबोधविहारतन्त्रसंसारचक्रगतये परमेश्वराय। श्रीशुक उवाच इत्यभिप्रेत्य नृपतेरभिप्रायं स यादवः सुहृद्भिः समनुज्ञातः पुनर्यदुपुरीमगात् शशंस रामकृष्णाभ्यां धृतराष्ट्रविचेष्टितम् पाण्डवान् प्रतिकौरव्ययदर्थं प्रेषितः स्वयम्। श्रीशुक उवाच अस्ति प्रास्तीति कंसस्य महिष्यौ भरतर्षभ हते भर्तरि दुःखार्ते ईयतु स्वपितुर्गृहान् पित्रे मगधराजाय जरासन्धाय दुःखिते वेदयाञ्चक्रतुः सर्वमात्मवैरूप्यकारणम् सतदप्रियमाकर्ण्यशोकामर्षयुतो नृपः अयादवीं महीं कर्तुं चक्रे परममुद्यमम् अक्षौहिणीभिर्विंशद्भिस्तिसृभिश्चापि संवृतः यदुराजधानीं मधुरान्यरुणत् सर्वतो दिशम् निरीक्ष्य तद्बलं कृष्ण उद्वेलमिव सागरम् स्वपुरन्तेन समृद्धं स्वकुलं च भयाकुलम् चिन्तयामास भगवान् हरिः कारणमानुषः तद्देशकालानुगुणं स्वावतारप्रयोजनम् हनिष्यामि बलं ह्येतद्भुवि भारं समाहितम् मागधेन समानीतं वंश्यानां सर्वभूभृताम् अक्षौहिणीभिः सङ्ख्यातं भटाश्वरथकुञ्जरैः मागधोऽपि न हन्तव्यो भूयः कर्ता बलोद्यमम् एतदर्थोऽवतारोऽयं भूभारहरणाय मे संरक्षणाय साधूनां कृतोऽन्येषां वधाय च अन्योऽपि धर्मरक्षायै देहः सम्भ्रियते मया विरामायाप्यधर्मस्य काले प्रभवतः क्वचित् एवं ध्यायति गोविन्दे मगधाधिपतिर्बली मधुरां सवनोद्यानां रुरोध बहुसैनिकः कलिङ्गश्चेकितानश्च दन्तवक्रविडूरथौ उल्मुखो वेणुदारी च साल्वश्चैद्यश्च दुर्मतिः पूर्वद्वारं समासाद्य रुरुधुर्मागधाज्ञया विन्दानुविन्दावावन्त्यौ विराटो दरदस्तथा एकलव्यो बाह्लिकश्च तथा पञ्चजनेश्वरः रुरुधुर्दक्षिणद्वारं पौण्ड्रकश्च महाबलः युधामन्युर्बृहत्क्षत्रशल्यो भूरिश्रवास्तथा उत्तमौजाश्च रुग्मी च द्रुमश्चैव सुदक्षिणः एते नियुक्ता राजानो जरासन्धेन भारत पश्चिमद्वारमासाद्य रुरुधुर्मधुरां पुरीम् द्रुपदः शिशुपालश्च त्रिगर्तोऽथ जयद्रथः शकुनिः सोमदत्तश्च कुलिन्दश्च महाबलः जरासन्धेन सहिताः सर्वे मदबलान्विताः उत्तरद्वारमासाद्य रुरुधुर्भरतर्षभ ते निरुध्य चतुर्द्वाराण्युद्वेलाम्भोधिसन्निभाः सिंहनादं प्रकुर्वन्तो दध्मुः शङ्खाननेकषः क्ष्वेलन्तो युद्धसन्नद्धा जघ्नुर्भेरीः सहस्रशः तद्वीरभूपालकदम्बजृम्भितं युगावसानार्णवघूर्णितोपमम् निशम्य कृष्णो न चचालचेतसा सृगालघोषं मृगराडिवोद्धतः एतस्मिन्नेव काले तु गगनात् सूर्यवर्चसौ रथावुपस्थितौ सद्यः ससूतौ सपरिच्छदौ आयुधानि च दिव्यानि पुराणानि यदृच्छया चक्रं सुदर्शनं घोरं सहस्रारं मनोरमम् गदा कौमोदकी गुरुवी नाम्ना कौमोदकी शुभा त्रिनतङ्कार्मुकश्रेष्ठं शार्गसंज्ञं गुणान्वितम् तीक्ष्णधारः शितमुखः खड्गो नन्दकसंज्ञितः
लघूशरचितौ रम्यौ तूणी चाक्षयसायकौ तुरगाः शैब्यसुग्रीवमेघपुष्पबलाहकाः हलञ्च बलभद्रस्य मुसलञ्च दृढङ्गुरु इत्येतान्यायुधान्याजौ गगनादागतानि सह दृष्ट्वा राजन् हृषीकेशः सङ्कर्षणमथाब्रवीत् पश्यार्यव्यसनं प्राप्तं यदूनां त्वावतां प्रभो एष ते रथ आयातोदयितान्यायुधानि च यानमास्थाय जह्येतद्व्यसनात् स्वान् समुद्धर एतदर्थं हि नौ जन्म साधूनामीश सत्कृतम् त्रयोविंशत्यनीकानां भूमेर्भारमपाकुरु एवं सम्मन्त्र्यदाशार्हौ दंशितौ रथिनां वरौ दंशितैश्च यदुश्रेष्ठैर्बहुभिश्च समन्वितौ निर्जग्मतुः पुरवराद्बलेनाल्पीयसा नृप निर्गत्य सदनात् कृष्णो वृष्णीनाहूय सर्वशः आज्ञापयामास तूर्णं चतुर्द्वारस्य पालने वसुदेवं च निषठं कृतवर्माणमुद्धवम् कृष्णो निर्यातयामास पूर्वद्वारेण भारत उग्रसेनं सुदामानं पृथुं विपृथुमेव च हरिर्निर्यातयामास द्वारेणानुत्तरेण वै सात्यकिञ्च गदञ्चैव प्रसेनं गान्धिनीसुतं हरिः प्रतीचिद्वारेण प्रेषयामास दुर्मदान् गोविन्दस्तु महातेजा स्वयं दारुकसारथिः आत्ताभीष्टप्रहरणः सङ्कर्षणसहायवान् उत्तरेण विनिर्गम्य द्वारेण जगदीश्वरः शङ्खं दध्मौ महाप्राणं दैत्यदानवभीषणम् आहदारुकमासीनं रथाग्रे माधवः स्मयन् रथं वाहय धर्मज्ञ यत्र तौ चैद्यमागधौ तर्पयामि नृपान् सर्वान् सायकैर्युद्धदुर्मदान् श्रीशुक उवाच इत्युक्तो दारुकस्तेन हयांस्तूर्णमचोदयत् व्यनदत्सिंहनादं च गोविन्दः परवीरः शङ्खमाध्माय रामोऽपि सिंहनादं व्यनीनदत् ततो भूत्परसैन्यानां हृदि चिन्तासवे पथुः पूर्वद्वारि नृपैः सार्धं यदूनां कदनं महत् आसीच्चतुर्भिरष्टानां तदद्भुतमिवाभवत् दक्षिणद्वार्यपि तथा गोविन्दाध्मातचेतसाम् आसीद्यदूनां कदनं राजन्यकटकेन वै अपरद्वार्यपि तथा यदूनां दृढधन्विनाम् आसीद्राजसमाजेन सङ्ग्रामो रोमहर्षणः ते हन्यमाना यदवो राजभिः शक्रविक्रमैः न चेलुः सङ्गराद्राजन् लोकद्वयजिगीषवः तत्र यादवशार्दूलो विष्णुस्त्रैलोक्यवल्लभः आससादमहाघोरौ यत्र तौ चैद्यमागधौ जरासुतस्तावभिवीक्ष्य माधवौ महाबलौघेन बलीयसावृणोत् ससैन्ययानध्वजवाजिसारथी सूर्यानलौ वायुरिवाभ्ररेणुभिः सुपर्णतालध्वजचिह्नितौ रथौ विलक्षयन्त्यो हरिरामयोर्मृधे त्रियः पुराट्टालकहर्म्यगोपुरं समाश्रिताः सम्मुमुहुः शुचार्दिताः हरिः परानीकपयो मुचां मुहुःशिलीमुखात्युल्बणवर्षपीडितम् स्वसैन्यमालोक्य सुरासुरार्चितं व्यघूर्णयच्छार्ङ्गशरासनोत्तमम् गृह्णन्निषङ्गादथ सन्दधच्छरान् विकृष्य मुञ्चञ्छितबाणसञ्चयम् निघ्नन् रथान् कुञ्जरवजियूथपान्निरन्तरं यद्वदलातचक्रम् ततः शशाङ्काकृतिपाञ्चजन्यं महारवं दैत्यकुलापचारम् मुखे निधायाशु पुपूरयादवानाश्वासयन् क्षत्रियकूटघट्टितान् नृपास्तदाकर्ण्यतु कर्णनिष्ठुरं क्रमेण निर्भिन्नहृदो बभूविरे
यदुप्रवीराश्च समुद्यतायुधारणे नृपाञ्जघ्नुरनीकसंयुताः ततश्चतुर्द्वारगतान् महीपतीन् यदुप्रवीराः परिभूय सर्वशः चक्रुशरौघैः सहसैकवाहिन आप्यायिताः शार्ङ्गरवेण शौरिणा ततो हरिञ्चैद्यपतिर्मण्डलीकृतकार्मुकः भर्त्सयन् कृष्णकृष्णेति तिष्ठ तिष्ठेति चाब्रवीत् तमभ्यधावद्गोविन्दो विमुञ्चन् सायकान् बहून् मण्डलीकृतकोदण्डस्तैलधौताञ्छितान् शरान् ततः पञ्चशरान् घोरानादाय दमघोषजः चतुर्भिस्तुरगानाशु विव्याधैकेन सारथिम् भूयो दशाशु सन्धाय विव्याधमधुसूदनम् व्यनदत्सिंहनादञ्च तदद्भुतमिवाभवत् ततस्तमाह गोविन्दः साधु साध्विति पूजयन् भो भो चैद्यमहेश्वासवीरोऽसि बलवानसि अतो मे पश्य दुर्बुद्धे धानुष्मत्वं स्वयं रणे इति ब्रुवति गोविन्दे राजानः सर्व एव ते विव्यधुर्निशितैर्बाणैर्यौगपद्येन माधवम् तांस्तान् प्रत्येकशः कृष्णो विद्ध्वा पञ्चभिराशुगैः सारथिं चतुरो वाहाननयत्यमसादनम् त्रिभिस्त्रिभिः शरैर्भूयोऽप्येकैकं नृपतीन् रणे वक्षस्यास्ये ललाटे च विव्याधयदुनन्दनः ततश्च 30 राज्ञान् 30 30भिः सायकैराशुचिच्छेदयदुपुङ्गवः तमघोषसुतस्यापि धनुश्छित्त्वा 3 शरैः ध्वजं च मुकुटच्छत्रे चकर्तप्रहसन्निव ततो दशहरिर्भल्लान् शार्ङ्गे सन्धाय माधवः आकर्णान्तं समाकृष्य चैद्यं विव्याधसङ्गरे तेन राजन्यकटकं विभ्रान्तं शरताडितम् कालान्तमारुतोद्धूतशैलद्रुमलतोपमम् त्रातारन्नाध्यगच्छद्वै हताश्वरथसारथिः शरान् विमुञ्चन् जलजं च पूरयन् विस्फूर्जयन् कार्मुकमुग्रपौरुषः विलोलयन् मागधसैन्यमाहवे निरन्तरं यद्वदलातचक्रम् निर्भिन्नकुम्भाः करिणो निपेतुरनीकशोऽश्वाशररुग्णकन्धराः रथा हताश्वध्वजसूतनायकाः पदातयश्छिन्नभुजोरुकन्धराः सञ्छिद्यमानद्विपदे भवाजिनामङ्गप्रसूताः शतशोऽसृगापगाः भुजाहयः पूरुषशीर्षकच्छपा हतद्विपद्वीपहयग्रहाकुलाः करोरुमीना नरकेशशैवला धनुस्तरङ्गायुधगुल्मसङ्कुलाः आस्फूर्जिता वृत्तभयानका महामणिप्रवेकाभरणाश्मशर्कराः प्रवर्तिता भीरुभयावहा मृधे मनस्विनां हर्षवहाः परस्परम् विनिघ्नतारीन्मुसलेन दुर्मदान् सङ्कर्षणेनापरिमेयतेजसा बलन्तदङ्गार्णवदुर्गभैरवं दुरन्तपारं मगधेन्द्रपालितम् क्षयं प्रणीतं वसुदेवपुत्रयोर्विक्रीडितं तज्जगदीशयोः परम् स्थित्युद्भवान्तं भुवनत्रयस्य यः समीहतेऽनन्तगुणस्वलीलया न तस्य चित्रं परपक्षनिग्रहस्तथापि मर्त्यानुविधस्य वर्ण्यते हतेषु सर्वसैन्येषु जरासन्धो महाबलः विद्रुतेष्ववशिष्टेषु रथेनैकेन सीरिणम् तावुभौ गिरिसङ्काशौ मत्ताविव महागजौ परस्परमयुध्येतां सामर्षौ बलशालिनौ मागधस्तु गदाङ्गुरुवीमादायामर्षविह्वलः भ्रामयित्वा शतगुणं चिक्षेपबलवक्षसि तामापतन्तीं तरसा गदां शृङ्गोपमाङ्गिरेः व्यंसयित्वा हलधरो मुधा चक्रे स्मयन्निव व्यर्थीकृत्य गदान् तस्य मुसलेन हलायुधः पोथयित्वा रथे क्षुब्धो निहत्य रथसारथी
जग्राहविरथं रामो जरासन्धं महाबलम् हतानीकावशिष्टासुं सिंहः सिंहमिवौजसा बध्यमानं हतानीकं पाशैर्वारुणमानुषैः वारयामास गोविन्दस्तेन कार्यचिकीर्षया समुक्तो लोकनाथाभ्यां व्रीडितो वीरसम्मतः वनं विविक्षुस्तपसे वारितः पथिराजभिः मुकुन्दोऽप्यक्षतबलो निस्तीर्णारिबलार्णवः गृहीत्वा मागधेन्द्रस्य धनं स्त्रीकोशवाहनम् विकीर्यमाणः कुसुमैस्त्रिदशैरनुमोदितः माधुरैरभिसङ्गम्य विज्वरैर्मुदितात्मभिः उपगीयमानविजयः सूतमागधबन्दिभिः शङ्खदुन्दुभयो नेदुर्भेरीतूर्याण्यनेकशः वीणावेणुमृदङ्गानि पुरं प्रविशति प्रभौ सिक्तमार्गां हृष्टजनां पताकाभिरलङ्कृतां निर्घुष्टां ब्रह्मघोषेण कौतुकाबद्धतोरणां निचीयमानो नारीभिर्माल्यदध्यक्षताङ्कुरैः निरीक्ष्यमाणः सस्नेहं प्रीत्युत्कलितलोचनैः आयोधनागतं वित्तमनन्तं वीरभूषणम् यदुराजाय तत्सर्वमाहृतं प्रादिशत्प्रभुः श्रीबादरायणिरुवाच तृतीये मासि भूयश्च राजा बार्हद्रथो बली दिवानिशन्तप्यमानः स्मरन् पूर्वपराभवम् आहूय सर्वान् भूपालान् चकारकदनोद्यमम् समत्स्यान् मालवांश्चेदीन् कुरुपाञ्चालकेरलान् कुलिन्दकुन्तलावन्तिकाशिगान्धारसृञ्जयान् कलिङ्गकेकयानान्ध्रान् दशार्णान् वङ्गसैन्धवान् माद्रान् त्रिगर्तान् सौवीरान् पार्वतेयांश्च सर्वशः आहूयाक्षौहिणिगणैस्त्रयोविंशतिभिर्युतः समागधानतिक्रम्य पश्चिमाभिमुखो ययौ आकर्षन्निव भूपालान् गजाश्वरथवल्लभान् आगत्य मधुरां रोद्धुं प्राविशद्यमुनातटे स्कन्धावारेण महता राजभिर्बहुभिर्युतः उपगीयमानो न्यरमत्सूतमागधबन्दिभिः तदा कर्ण्यरणोद्योगं मागधस्य बलीयसः मन्त्रयामास शर्वर्यां कृष्णः सङ्कर्षणादिभिः वसुदेवोद्धवाक्रूरशैनेयाहुकसारणैः पतिरालोच्य शर्वर्यां संयन्निर्धारितक्रियः उषस्यनुदिते सूर्ये समाहूय भटोत्तमान् त्रिधा विभज्य गोविन्दः स्वसेनां चतुरङ्गिणीं न्ययोजयदमेयात्मा मगधेन्द्रबलं प्रति सङ्कर्षणं च हार्दिक्यं गदं सारणमेव च वामेन प्रेषयामास मार्गेण मधुसूदनः सात्यकिं विपृथुं चैव पृथुमुद्धवमेव च दक्षिणेनैव मार्गेण प्राहिणोत्सेनया सह स्वयं कतिपयैर्युक्तो रथैः कमललोचनः अग्रे मगधराजस्य प्रविवेश महद्बलम् सा सेना बहुनागाश्वरथपादातिसङ्कुला प्रसुप्ता यमुनातीरे विस्रब्धा रमते सुखम् उदयाद्रिं समारोहत्यर्के तमसि नश्यति नीडस्थेष्वेव कूजत्सु विहङ्गेषु ततस्ततः विकसत्सु सरोजेषु गायत्स्वलिकुलेषु च प्रविवेशबलं भीमं मगधेन्द्रस्य दुर्जयम् हयाश्चाबद्धवैराणाः श्रेणीबद्धाः समन्ततः कुञ्जराश्च तदा राजन्ननारोपितपञ्जराः अनादत्तप्रहरणाभटाश्चाबद्धमूर्धजाः अप्रविष्टात्मवर्माणस्तदा नारूढवाहनाः रथाश्चाबद्धतुरगाः सर्वतोऽनुद्धृतध्वजाः
सेनायां मगधेन्द्रस्य प्रवेशे पीतवाससः। त्रिदिक्ष्वा पतितं सैन्यं दृष्ट्वा तद्राजमण्डलम् इति कर्तव्यतामूढं विभ्रान्तं समपद्यत। केचिद्भटाः समापेतुर्भयात् केचिच्च दुद्रुवुः केचिदात्तप्रहरणास्त्वभिसस्रुररीन्द्रणे केचिद्विभिन्नवर्माणश्छिन्नपादोरुबाहवव रिपूनेवाभ्यवर्तन्त क्रोधोद्धृत्तारुणे क्षणाः केचिद्धयानपर्याणानारुह्य दृढविक्रमाः मर्दयन्तो रिपून् युद्धे विमलं लेभिरे यशः। राजानः सहसोद्बुद्ध्य दृष्ट्वा सैनिकसंक्षयम् विना रणोपस्करणं चक्रुः केचन सङ्गरम् केचिद्विसृज्य शिबिरं विविशुर्गहनं वनम् केचिन्मागधमासाद्य विजयस्वेति चाब्रुवन् रथेनैकेन गोविन्दः प्रविश्य रिपुवाहिनीम् जघानसुबहून् वीरान् सायुधान् सरणोद्यमान् सङ्कर्षणोऽपि बलवान् महत्या सेनया वृतः बलं प्रविश्य वामेन मर्दयामास मागधम् शैनेयोऽपि महाबाहुर्दक्षिणेनैव वर्त्मना प्रविश्य चतुरङ्गेण सैन्येन महतार्दयत् एवं सा व्यथिता सेना मगधेन्द्राभिरक्षिता दुद्रावत्रास्यमाना वै क्षणमात्रं दिशो दश ततोऽनुद्रुत्य वार्ष्णेयः सात्यकिः पञ्चयोजनम् निहत्य मागधं सैन्यं जयी व्यावर्तताहवात् मतङ्गजान् पर्वतसन्निभान् बहून् निगृह्य सोपस्करतोमराङ्कुशान् रथांश्च शस्त्रध्वजवाजिसंयुतान् निनाय कृष्णो मधुरां मनोरमाम् छत्राणि हेमाम्बररत्नमिश्रितान्यनेकबालव्यजनानि माधवः किरीटपट्टाङ्गदकुण्डलांशुकान्यवाप कृष्णो गणितानि संयुगे हलायुधो मागधकोशवाहान् प्रजावरोधायुधभूषणादिकम् नियोजितः कंसभिदारणार्जितं यदुप्रवीराय धनं न्यवेदयत्। श्रीशुक उवाच मागधस्तुरणश्लाघी माधवेन पराजितः जगामशोणितपुरं बाणं द्रष्टुं बलेः सुतम् तं तथा यान्तमाकर्ण्यवृतराजन्यमण्डलम् मित्रं पराजितं युद्धे विष्णुना दानवेश्वरः अलङ्कृतैर्गजैरश्वैर्विचित्रस्यन्दनैर्भटैः वारकान्ताकदम्बैश्च सूतमागधवन्दिभिः ध्वजैः पताकैश्छत्रैश्च माङ्गल्यैः पटहस्वनैः सुवर्णतोरणैश्चित्रैर्दीपैः कलशदर्पणैः उपतस्थे जरासन्धं बाणो बाहुसहस्रवान् तौ दृष्ट्वा परमस्निग्धौ परस्परमनोनुगौ पूजाञ्चक्रतुरन्योमन्योन्यप्रियकारिणौ ततो ब्रवीज्जरासन्धो बाणमाभाष्य संसदि दानवेन्द्रनिबोधेदङ्गोपेनाधर्मचारिणा रात्रौ चौर्यप्रतापेन वञ्चितोऽस्मि दुरात्मना गृहीता बहवस्तुङ्गा मातङ्गा मदशालिनः तुरङ्गमाश्च बहवो रथाश्च सपरिच्छदाः द्वन्द्वेन सज्जमानं मामिमे भूपानसेहिरे निरुद्धस्तैरहं भूपैरेतैः समसुखासुखैः त्वत्सन्निधिमिहायातः साहाय्यं कुरु मे प्रभो इत्युक्तस्तन्निजपुरं प्रवेश्य बलिनन्दनः स राजमण्डलायाशु कारयामास सत्क्रियाम् भोजनस्नानशयनगन्धताम्बूलपूर्वकैः अर्हणैरर्हयामास स राजन्यञ्जरासुतम् तं भुक्तवन्तं विश्रान्तं दृष्टदर्शनकौतुकम् अलङ्कृतं सह नृपैरासीनं काञ्चनासने उवाच दानवपतिर्नृपाना भाष्यसादरम् बाण उवाच
जरासन्धनिबोधेदन्नं मृषा कथ्यते मया एते गजा इमे चाश्वा इदं राज्यमिमाः प्रजाः त्वदधीनमिदं विश्वं यच्चान्यद्वस्तु विद्यते। श्रीशुक उवाच इत्युक्त्वा प्रददौ तस्मै मागधाय बलेः सुतः गजानां 6,000 रथानां नियुतं तथा प्रयुतं चतुरङ्गाणां मनोमारुतरं हसां दानवानां प्रसिद्धानां मायासङ्ग्रामवेदिनां 300 स्वात्मसाम्यानां ददौ बाणो बलेः सुतः विचित्रशिबिकाच्छत्रव्यजनाकल्पवाससाम् असङ्ख्यातं ददौ राजन् भाण्डशय्यासनादिकम् कुम्भाण्डं कूपकर्णं च मन्त्रिणौ दैत्यसत्तमौ आज्ञापयामास बाणः साहाय्यार्थं कुरुद्वः क्वसुरासुरसङ्घातसंहारणपटुर्हरिः कुम्भाण्डकूपकर्णौ क्ववराकौ बाणमन्त्रिणौ अजानन्तो विष्णुशक्तिं भूपाला विनशिष्णवः चक्रुर्भूयो रणोद्योगं मागधेन प्रचोदिताः बाणेन समनुज्ञातो मागधः शोणितात्पुरात् निर्गत्यानेकभूपालचतुरङ्गबलान्वितः दिनैः कतिपयैर्भूयो मधुरामन्वपद्यत सन्निरुध्य पुरद्वारं गोपुराट्टालतोरणैः दीर्घिकोपवनोद्यानैरुपेतं सालभूषितम् कुन्तैः कुठारैः कुद्दालैर्दण्डभारैश्च भूरिभिः कर्षणस्थैश्च पाषाणैर्बभञ्जपरितः पुरम् भज्यमाने वने तस्मिन् श्रुत्वा मागधमागतम् सन्नाहभेरीः सन्नाद्य रामकृष्णावमर्षिणौ रथाश्वकुञ्जरानीकैः सायुधैः सपरिच्छदैः सात्यकिं कृतवर्माणमुग्रसेनं तथा गदम् आहुकं वसुदेवं च पुरस्कृत्य महाबलौ निर्जग्मतुरसम्भ्रान्तौ दीप्तौ केसरिणौ यथा मधुराया विनिर्गत्य कृष्णः कमललोचनः पाञ्चजन्यं महाशङ्खं प्रदध्मौ रिपुभूषणम् ततः प्रववृते युद्धं यदूनां क्षत्रियैः सह कुम्भाण्डकूपकर्णौ च दानवौ बाणमन्त्रिणौ दैत्यसैन्येन महतावृतौ मायाविशारदौ युधाते महावीर्यौ मायया वृष्णिभिः सह स्वसैन्यं मायया क्लिष्टं दृष्ट्वा यादवसत्तमः विज्ञानास्त्रेण तन्मायामपास्य निमिषान्तरे सात्यकिं कृतवर्माणं चोवाचाहवलालसौ आभ्यां भवन्तौ रणदुर्मदाभ्यां रणं सुघोरं कुरुतं रणप्रियौ तावेव मुक्तौ कदनं भयानकं महाबलौ सम्प्रति चक्रतुर्नृप चापेनैकेन गोविन्दः क्षत्रियैः शतसंमितैः युधेन हि तच्चित्रं राजन् विश्वात्मनो हरेः केचिद्धताः समापेतुः कुञ्जराश्छिन्नपुष्कराः निपेतुर्बहवो राजंस्तुरङ्गाः कृत्तकन्धराः विशीर्णैरास्तृता पृथ्वी स्यन्दनैश्छिन्नबन्धनैः भटाश्च रुधिराक्ताङ्गाश्छिन्नपादोरुबाहवः पेतुः कृत्तमहामूलाः किंशुका इव पुष्पिताः शार्ङ्गमुक्ताः शरगणाः कङ्कबर्हिणवाससः तैलाक्तानतपर्वाणः स्वर्णपुङ्खा अयोमुखाः एकैकस्मिन् 10 भटे चाश्वे 100 रथे रथे च साहस्रमयुतं च गजे गजे अदृश्यन्तपरानीके तदद्भुतमिवाभवत् तथा तैरर्द्यमानेषु चतुरङ्गेषु मागधः रथेन क्रोडचिह्नेन बलभद्रमुपाद्रवत् सपूर्ववैरं नृपतिः स्मरन् दृशा रथं महाकाञ्चनतालकूबरम्
आलक्ष्य दूरादधिगम्य रंहसा जरासुतः प्राह हलायुधं गदी आदत्स्वते मुसलं रामतूर्णं येनाहितानिच्छसि जेतुमाहवे बलं च बाह्वोस्तव दर्शयाशु मे यावद्गदान्न प्रहराम्यहं त्वयि इत्येवमुक्तो मगधेश्वरेण सङ्कर्षणो मर्षणविह्वलेक्षणः आदाय घोरं मुसलं तटित्प्रभं दण्डं यथा सूर्यसुतो युगक्षये आवर्तयित्वा मुसलं हलायुधः सहस्रकृत्वो रिपुदर्पहारिणम् धूमाङ्कुरोद्गारिणमाशु तस्मै चिक्षेपराजन् व्यनदद्धरिर्यथा रामबाहुविमुक्तेन मुसलेन जरासुतः साश्वसूते रथे क्षुण्णे क्षणेन व्यंसितः स्वयम् ततः कालायसीं गुरुवीं गिरिकूटोपमां गदाम् बिभ्रद्गुरुवीं पदा पृथ्वीं चालयन्नभ्यगाद्बलम् तमापतन्तमालोक्य विरथं रोहिणीसुतः तमेवाभ्यद्रवत्पद्भ्यां विसृज्य स्यन्दनं रणे पश्यतां सर्वभूतानां मागधः क्रोधविह्वलः आवर्तयन् गदां गुर्वीमयः सारमयीं दृढाम् अभ्येत्य गदया रामं प्रजहारननाद च तां गदां पतितां वक्षस्य श्मकुट्टनिभां दृढाम् वामेन जगृहे रामः स्वहस्तेन कुरुद्वः विसृज्य स गदां तूर्णमुरसा हत्यमागधम् जग्राहाश्लिष्य बलिनं बलवान् रोहिणीसुतः बबन्धपद्भ्यां जठरं मागधस्य हलायुधः चकारकुक्षौ तत्कण्ठं ततस्तौ पेततुर्भुवि तयोर्निपततो राजन् उपर्यासीद्धलायुधः तं मागधः क्षणेनाधश्चकारामितविक्रमः तत उत्थाय तौ वीरौ क्रोधसंरक्तलोचनौ भूयो जगृहतुर्घोरौ मत्तौ द्वाविव कुञ्जरौ तावुभौ परमक्रुद्धौ परस्परवधैषिणौ उरसोरः समाहत्य भीमौ चकृशतूरणे एवं धनुःशतशतं तावाकृष्य परस्परम् निकटस्थान् द्रुमान् शैलांश्चूर्णयामासतुर्नृप तं विसृज्य जरासन्धो गदामादाय दुर्मदः उदतिष्ठदमेयात्मा रामोऽपि बलिनां वरः क्षणादादत्तमुसलं प्रहर्तुमुपचक्रमे तं कामपालो मुसलेन मूर्ध्नि जतृण्यंसे भुजयोर्नाभिदेशे शङ्खे च जानौ जठरे च वक्षस्यनेकशो वै प्रजहारयुद्धे तं मागधो वक्षसि कन्धरे च मुखे ललाटे चुबुके तथांसे नाभौ नितम्बे च तथैव पार्श्वे समं समानी प्रजहार रामम् एवं प्रहरतोस्तत्र राममागधयोर्मृधे राजानो रणसंविघ्ना बभूवुर्भृशपीडिताः क्रमेण ते विमनसो निवृत्तकदनोद्यमाः आसन्नासन्ननिधनं मन्वानामागधेश्वरम् सात्यकिस्तु महातेजाः सङ्गरे बाणमन्त्रिणा युध्यमानस्त्रिभिर्बाणैः कुभाण्डेन समर्पितः सोऽतिविद्धो महाबाहुः क्रुद्धः सर्प इव श्वसन् आददे पञ्चनाराचान् कुम्भाण्डं हन्तुमाहवे ततो हाहारवो जज्ञे सेनायान् दैत्यमन्त्रिणः सात्यकिस्तु महाबाहुराकृष्याकर्णमाशुगैः विव्याधकुरुशार्दूलकुम्भाण्डं बाणमन्त्रिणम् नाभौ कण्ठे ललाटे च हृदि मूर्ध्न्यपि दानवम् अतिविद्धो रथोपस्थे निशसादविचेतनः तं विचेतनमालोक्य दुर्मनास्तस्य सारथिः अपोवाहरणात्तूर्णं रथेन भरतर्षभ कूपकर्णस्तु दैतेयः प्रसक्तः कृतवर्मणा गतं कुम्भाण्डमालोक्य प्राप्तं च प्राणसंशयम् विसृज्य कृतवर्माणमपायात् समराङ्गणात्
तौ विसृज्य रणं दैत्यावनापृच्छ्य च भूपतिम् अविसृष्टौ मागधेन हतशेषबलान्वितौ दैत्यौ तेनैव मार्गेण जग्मतुः शोणितं पुरम् बाणसेनाङ्गतान् दृष्ट्वा शस्त्रौघेण भृशार्दिताः राजपुत्रा विमनसो बभूवुर्नृपसत्तमा गताञ्च दानवीं सेनां श्रान्तांश्च धरणीपतीन् दृष्ट्वा कृष्णञ्च युध्यन्तं रामस्य ववृधे बलम् समागधं गृहीत्वा जौमौलौ वामेन पाणिना प्रहर्तुमैच्छच्छिरसि मुसलेन हलायुधः ततोऽन्तरिक्षे घनघोषघर्घरां शुश्राववाणीं विशदाशरीरिणीम् न रामवध्यो भवता जरासुतः सुखी निवर्तस्वरणादिति स्फुटम् वचस्तदाकर्ण्यहलायुधो बली विसृज्य चास्थाय रथं रणाङ्गणात् न्यवर्तत ब्रह्मर्षिसिद्धसङ्घैरभिष्टुतो मागधसूतवन्दिभिः जरासुतः सम्प्रति नम्रकन्धरो नृपैश्च युद्धाभिजितैः समन्वितः हतावशिष्टाल्पबलेन संवृतो निवृत्तयुद्धः प्रययौ स्वकं पुरम् गोविन्दस्तु महातेजाः सपत्नाञ्छरसञ्चयैः आच्छाद्य भूपान् विद्राव्य हत्वा च सुबहून् रणे संस्तूयमानः सन्तुष्टैः सूतमागधवन्दिभिः ब्राह्मणैश्च महाविद्यैः स्तोत्रं कुर्वद्भिरुच्चकैः अन्वीयमानो भगवान् प्राविशन्मधुरां पुरीम् हृष्टपुष्टजनाकीर्णान् तुङ्गप्राकारतोरणाम् चलत्कदलिकोपेतान् दीपाङ्कुरविराजिताम् प्रविशन् राजमार्गेण स्त्रीभिः प्रासादसंस्थितैः पुष्पैश्च लाजाञ्जलिभिः कीर्यमाणो व्यराजत उपायनानि दिव्यानि पुष्पस्रगनुलेपनान् प्रियङ्करा माधवाभ्यामुपाजह्रुः पुरौकसः एवं स राजमार्गेण गत्वा यादवसत्तमः सभां प्रविश्य विपुलामुपविश्य वरासने रामेण सहितो वीरश्यैनेयेन च धीमता पूजितो यदुभिर्विप्रैर्दिविशक्र इवामरैः तत्रासीनैर्बुद्धिमद्भिर्यदुवृद्धैर्महात्मभिः उग्रसेनोद्धवमुखैरक्रूरप्रमुखैर्हरिः समाभाष्याभ्यनुज्ञातः सङ्कर्षणसहायवान् द्रष्टुकामो महादुर्गं गोमन्तं पर्वतोत्तमम् निर्गम्य मधुरां प्रातर्दक्षिणाभिमुखो ययौ स रामानुगतः श्रीमानुत्तीर्य यमुनां हरिः देशान् बहूनतिक्रम्य पर्वतान् सरितो गिरौ गच्छन् क्वचिद्वनोद्देशे वृक्षमूलनिवासिनम् ददर्श कञ्चन मुनिं जटामण्डलमण्डितम् चीरकृष्णाजिनधरं कमण्डलुविराजितम् समाधौ समुपाविष्टं तेजसा भास्करोपमम् फलमूलकृताहारं वृतं शिष्यशतैर्मुनिम् दृष्ट्वा परमसन्तुष्टौ रामकृष्णौ जगत्पती प्रणामं चक्रतुर्वीरौ यथा न्यायमतन्द्रितौ इदं चोवाच भगवान् कृष्णस्तं मुनिपुङ्गवम् नमस्ते भार्गव श्रीमञ्जामदग्न्यतपोधन रामकृष्णौ स्मृता वावां क्वचित्ते श्रवणं गतौ इत्युक्तस्तेन धर्मात्मा वासुदेवेन भार्गवः निरीक्ष्य माधवौ प्राह प्रीत्युत्फुल्लमुखे क्षणः स्वागतं ते यदुश्रेष्ठसाग्रजाय महात्मने जाने त्वां यदुषूत्पन्नं भगवन्तमधोक्षजम् कार्याणां कारणं पूर्वं जगतामादिपूरुषम् नमस्ते पुण्डरीकाक्ष विश्वलोकैककारण किमर्थमिह सम्प्राप्तौ भवन्तौ विश्ववन्दितौ इत्युक्तौ जामदग्न्येन प्राहतु रामकेशवौ गोमन्तं द्रष्टुमिच्छावो दुर्गहेतोरिति प्रभो
तदा कर्ण्याब्रवीद्रामो जामदग्न्यो हि जनार्दनम् एवमस्तु महाबाहो गोमन्तं गच्छ साग्रजः करवीरपुरन्नाम तन्मूले परिपालितम् सृगालवासुदेवेन स युवान्न सहिष्यति तं हत्वा समरे शैलं गोमन्तं साध्ववाप्स्यथ इत्युक्तौ तेन रामेण जामदग्न्येन माधवौ तमनुज्ञाप्य सर्वज्ञं जग्मतुर्दक्षिणामुखे तौ तथा यदुषार्दूलौ गच्छन्तौ दक्षिणापथम् ददर्शतुश्च गोमन्तमभ्रङ्कषमहाद्रुमम् करवीरपुरं चैव तन्मूले तुङ्गतोरणम् दृष्ट्वा विचित्रप्राकारं हर्म्यप्रासादगोपुरम् शङ्खमाध्मापयामास शङ्खचक्रगदाधरः तस्य शङ्खध्वनिं श्रुत्वा भूपालः क्रोधविह्वलः सृगालवासुदेवाख्यः प्रत्यगाद्यदुनन्दनौ सोऽभ्येत्य बहुपादातितुरङ्गरथकुञ्जरः अभ्यवर्षच्छरौघेण छादयन्निव माधवौ तदनीकमनाधृष्यन् दृष्ट्वा यादवसत्तमौ योधयामास तुर्वीरौ द्वावेवाजौ पदातिनौ सैन्यं च बाणपूगेन व्यथितं भृशविह्वलम् दृष्ट्वा सृगालभूपालस्तावधावदमर्षणः तमायान्तमभिप्रेक्ष्य रथिनं धृतकार्मुकः न्यवारयद्वासुदेवो वेलेव वरुणालयम् तावुभौ परमक्रुद्धौ वासुदेवौ महाबलौ युधाते तथान्योन्यमन्योन्यवधकाङ्क्षिणौ स तथा विद्यमानस्य वासुदेवस्य सङ्गरे शिरोजहारगोविन्दः क्षणेन मुकुटोज्ज्वलम् ततस्तत्सैनिकाः सर्वे हतशेषाः कुरुद्वः कृष्णेन स्वामिनि हते दुद्रुवुः सर्वतो दिशम् ततस्तौ रामगोविन्दौ करवीरपुरं महत् प्रविश्य पूजितौ विप्रैर्वणिग्भिश्च यथा प्रियः तद्गजाश्वरथानीककोशादिधनसञ्चयम् मधुरां प्रेषयामास तदीयैर्भृत्यपूरुषैः श्रीशुक उवाच गोमन्तं पर्वतश्रेष्ठं तुङ्गद्रुमलतान्वितम् सालतालतमालाढ्यं प्रियालाशोकशोभितम् कदम्बनीपहिन्तालपूगपुन्नागशोभितम् आरुह्य कदलीषण्डमण्डितं मत्तकोकिलम् भ्रमद्भ्रमरसङ्घातं प्लवगाकम्पितद्रुमम् फलभारनतस्कन्धैर्नारिकेलैर्विराजितम् बहुप्रस्रवणोपेतं सुच्छायन्निर्मलोदकम् रम्यं ददृशतुर्वीरौ प्रदेशं रामकेशवौ तत्र प्रवर्षणं नाम शृङ्गं पर्वतमूर्धनि अवापतुर्यत्र मेघा नित्यं वर्षन्त्यविक्लवाः तत्रारुह्य यदुश्रेष्ठौ पश्यन्तौ हि दिशो दश रममाणौ यथा काममूषतुः पर्वतोत्तमे एतस्मिन्नेव काले तु क्षीरोदे सागरोत्तमे निवासे देवदेवस्य शङ्खचक्रगदाभृतः उपासीनो महाबाहुः श्रीमान् वैरोचनो बलिः जहारदेवदेवस्य किरीटं रत्नचित्रितम् इन्द्रनीलसहस्राढ्यं गोमेदकशताचितम् पद्मरागमहानीलमुक्ताफलविराजितम् पुष्यरागप्रवालाढ्यं दिव्यकाञ्चननिर्मितम् हृतं दानववीरेण विदित्वा पुरपालकः तमन्वधावत्वरितं वैनतेयो विहङ्गराट् तमन्तरे समासाद्य दानवेन्द्रं दुरासदम् कृत्वा युद्धं महाघोरं जित्वा दानवपुङ्गवम् गृहीत्वा रत्ननिचयं किरीटं भास्करोपमम् आगच्छन् ददृशे देवं देवकीनन्दनं हरिम्
वसन्तं साग्रजं रम्ये गोमन्ते पर्वतोत्तमे तस्य मूर्ध्नि निधायाशु किरीटं दिव्यभूषणम् प्रणम्य पादयोर्मूर्ध्ना स्तोतुं तमुपचक्रमे नमो नमः कारणपूरुषाय नारायणायाखिलवल्लभाय सुरारिसंहारणकारणाय नारायणायाखिलकर्मसाक्षिणे हिरण्यगर्भत्वमुपेत्य मूले सृजस्य शेषं भुवनं स एव नारायणात्मन् परिपासि भूयो जहारचान्ते भगवन् शिवात्मन् तन्त्वा यदोर्वंशकरं सुरेशं जानेऽवतीर्णं भुवने वृषाकपिम् अहं हि भृत्यस्तव वैनतेयो ब्रूहि क्रियां किं करवाणि देव श्रीशुक उवाच इत्युक्त्वा देवदेवेशं प्रणिपत्य विहङ्गराट् जानुनी धरणीं कृत्वा तस्थौ प्राञ्जलिरग्रतः तं दृष्ट्वा यादवश्रेष्ठो गरुडं पक्षिपुङ्गवम् प्रीत्युत्फुल्लमुखो दोर्भ्यां पस्पर्शाङ्गं तदुत्तमम् गच्छ भद्र यथा काममेहि काले मया स्मृतः इत्युक्त्वा तं विसृज्योभावीश्वरौ रामकेशवौ फलमूलकृताहारौ पीतकौशेयवाससौ अवरुह्य गिरेः शृङ्गात् करवीरपुरङ्गतौ तत्र तौ चतुरो मासानुषित्वा भरतर्षभ महत्या सेनया सार्धं जग्मतुर्मधुरां पुरीम् शृगालन्निहतं श्रुत्वा मागधः क्रोधविह्वलः आजगाम कुरुश्रेष्ठमहत्या सेनया वृतः तेन सार्धमभूद्युद्धं सप्ताहं रामकृष्णयोः तदा पराजितो युद्धे मागधो बहुसैनिकः जगाममागधानेव बहुभिः क्षत्रियैः सह रामकृष्णौ च धर्मज्ञौ सूतमागधवन्दिभिः स्तूयमानौ विविशतुः सानुगौ मधुरां पुरीम् एवं 17 कृत्वस्तावदक्षौहिणी बलः युधे मागधो राजा यदुभिः कृष्णपालितैः अक्षिण्वत बलं सर्वं वृष्णिभिः कृष्णतेजसा हतेषु तेष्वनीकेषु त्यक्तो यादरिभिर्नृप 18 आगामिनि तदन्तरा नारदप्रेषितो वीरो यवनः प्रत्यदृश्यत रुरोधमधुरामेत्यतिसृभिर्म्लेच्छकोटिभिः नृलोके चाप्रतिद्वन्द्वो वृष्णीन् श्रुत्वात्मसंमितान् तं दृष्ट्वा चिन्तयत्कृष्णः सङ्कर्षणसहायवान् अहो यदूनां वृजिनं प्राप्तं ह्युभयतो महत् यवनोऽयं रुणध्यस्मानद्यश्वो वा महाबलः मागधोऽभ्येति दुष्टात्मा परश्वो नैव संशयः आवयोर्युध्यतोरस्य यद्यागच्छेज्जरासुतः बन्धून् वधिष्यत्यथवा नेष्यते स्वपुरीं बली तस्मादद्य विधास्यामो दुर्गं द्विपददुर्गमम् तत्र ज्ञातीन् समाधाय यवनं घातयामहे इति सम्मन्त्र्य भगवान् दुर्गं 12 योजनम् अन्तः समुद्रे नगरं कृष्णोद्भुतमचीकृपत् दृश्यते यत्र हि त्वाष्ट्रं विज्ञानं शिल्पनैपुणम् रथ्या चत्वरवीथीभिर्यथा वास्तु विनिर्मितम् सुरद्रुमलतोद्यानविचित्रोपवनान्वितम् हेमशृङ्गैर्दिवस्पृग्भिः स्फाटिकाट्टालगोपुरैः राजतारपुटैः कोष्ठैर्जुष्टं हेमस्वलङ्कृतैः रत्नकूटैर्गृहैर्हेमैर्महामरतकस्थलैः वास्तोष्पतीनां च गृहैर्वलभिभिश्च निर्मितम् चातुर्वर्ण्यजनाकीर्णं यदूनां च गृहैर्लसत् सुधर्मां पारिजातं च महेन्द्रः प्राहिणोद्धरेः यत्र चावस्थितो मर्त्यो मर्त्यधर्मैर्वियुज्यते यत्प्रियं देवदेवस्य विष्णोः क्षीरोदवासिनः
श्यामैककर्णान् वरुणो हयान् शुक्लान् मनोजवान् ददौ सहस्रसङ्ख्यातान् देवदेवायतो यराट् अष्टौ निधिपतिः कोशान् रत्नपूर्णानवीक्षयान् तथान्ये लोकपालाश्च ददुस्वाधिकृतं धनम् यद्यद्भगवता दत्तमाधिपत्यं स्वसिद्धये सर्वं प्रत्यर्पयामासुरहरौ भूमिगते नृप तत्र योगप्रभावेण नीत्वा स्वान् भगवान् हरिः मधुरायाश्च रामेण कृष्णः समनुमन्त्रितः निर्जगामपुरद्वारात् पद्ममाली निरायुधः श्रीशुक उवाच तं विलोक्य विनिष्क्रान्तमुज्जिहानमिवोडुपम् दर्शनीयतमं श्यामं पीतकौशेयवाससम् श्रीवत्सवक्षसं भ्राजत्कौस्तुभामुक्तकन्धरम् पृथुदीर्घचतुर्बाहुन्नवकञ्जारुणे क्षणम् नित्यप्रमुदितं श्रीमत्सुकपोलं शुचिस्मितम् मुखारविन्दं बिभ्राणं स्फुरन्मकरकुण्डलम् वासुदेवो ह्ययमिति पुमान् श्रीवत्सलाञ्छनः चतुर्भुजोरविन्दाक्षो वनमाल्यतिसुन्दरः लक्षणैर्नारदप्रोक्तैर्नान्यो भवितुमर्हति निरायुधश्चलं पद्भ्यां योत्स्येनेन निरायुधः इति निश्चित्य यवनः प्रद्रवन्तं पराङ्मुखम् अन्वधावज्जिघृक्षुस्तन्दुरापमपि योगिनाम् हस्तप्राप्तमिवात्मानं हरिणा सपदे पदे नीतो दर्शयता दूरं यवनेशोद्रिकन्दरम् पलायनं यदुकुले जातस्य तव नोचितम् इति क्षिपन्ननुगतो नैनं प्रापाहताशुभः एवं क्षिप्तोऽपि भगवान् प्राविशद्गिरिकन्दरम् सोऽपि प्रविष्टस्तत्रान्यं शयानं ददृशे नरम् नन्वसौ दूरमानीयशेते मामिह साधुवत् इति मत्वाच्युतं मूढस्तं पदा समताडयत् स उत्थाय चिरं सुप्तः शनैरुन्मील्यलोचने दिशो विलोकयन् पार्श्वे तमद्राक्षीदवस्थितम् स तावत्तस्य रुष्टस्य दृष्टिपातेन भारत देहजेनाग्निना दग्धो भस्मसादभवत्क्षणात् राजोवाच को नाम स पुमान् ब्रह्मन् कस्य किं वीर्य एव वा कस्माद्गुहाङ्गतः शिष्ये किं तेजा यवनार्दनः श्रीशुक उवाच स इक्ष्वाकुकुले जातो मान्धातृतनयो महान् मुचुकुन्द इति ख्यातो ब्रह्मण्यः सत्यसङ्गरः स याचितः सुरगणैरिन्द्राद्यैरात्मरक्षणे असुरेभ्यः परिभ्रष्टैस्तद्रक्षां सोऽकरोच्चिरम् लब्ध्वा गृहांस्ते स्वः पालं मुचकुन्दमथा ब्रुवन् राजन् विरमतां कृच्छ्राद्भवान्नः परिपालनात् नरलोकं परित्यज्य राज्यं निहतकण्टकम् अस्मान् पालयतो वीरकामास्ते सर्व उज्झिताः सुता महिष्यो भवतो ज्ञातयो मात्यमन्त्रिणः प्रजाश्च तुल्यकालीनानाधुना सन्ति कालिताः कालो बलीयान् बलिनां भगवानीश्वरो व्ययः प्रजाः कालयते क्रीडन् पशुपालो यथा पशून् वरं वृणीष्व भद्रन्ते ऋते कैवल्यमात्मनः एक एवेश्वरस्तस्य भगवान् विष्णुरव्ययः एवमुक्तः स वै देवानभिवाद्य महायशाः अयाचत गुहाविष्टो निद्रां तु बहुकालिकीम् तथेत्युक्तस्तु तैर्देवैर्मुचुकुन्दो महामनाः अशयिष्टगुहाविष्टो निद्रया देवदत्तया यवने भस्मसान्नीते भगवान् सात्वतर्षभः आत्मानं दर्शयामास मुचुकुन्दाय धीमते तमालोक्य घनश्यामं पीतकौशेयवाससम्
श्रीवत्सवक्षसं भ्राजत्कौस्तुभेन विराजितम् चतुर्भुजं रोचमानं वैजयन्त्या च मालया चारुप्रसन्नवदनं स्फुरन्मकरकुण्डलम् प्रेक्षणीयं त्रिलोकस्य सानुरागस्मिते क्षणम् आपीच्य वयसं मत्तमृगेन्द्रोदारविक्रमम् पर्यपृच्छन्महाबुद्धिस्तेजसा तस्य विस्मितः शङ्कितः शनकैराजा दुर्धर्षमतितेजसा मुचुकुन्द उवाच को भवानिह सम्प्राप्तो विपिने गिरिगह्वरे पद्भ्यां पद्मपलाशाभ्यां विचरस्युरुकण्टके किं स्वित्तेजस्विनां तेजो भगवांस्त्वं विभावसुः सूर्यः सोमो महेन्द्रो वा लोकपालोपरोऽपि वा मन्ये त्वां देवदेवानां त्रयाणां पुरुषर्षभम् यद्भाससे गुहाध्वान्तं प्रदीपः प्रभया यथा शुश्रूषतामव्यलीकमस्माकं नरपुङ्गव स्वजन्मकर्मगोत्रं वा कथ्यतां यदि रोचते वयं तु पुरुषव्याघ्र ऐक्ष्वाकाः क्षत्रबन्धवः मुचुकुन्द इति प्रोक्तो यौवनाश्वात्मजः प्रभो चिरप्रजागरः श्रान्तो निद्रयोपहतेन्द्रियः शयेऽस्मिन् विपिने कामं केनाप्युत्थापितोऽधुना सोऽपि भस्मीकृतो नूनमात्मीयेनैव पाप्मना अनन्तरं भवान् श्रीमान् लक्षितो मित्रशासनः तेजसा ते विषह्येण भूरि द्रष्टुं न शक्नुमः हतौजसो महाभागमाननीयोऽसि देहिनाम् एवं सम्भाषितो राज्ञा भगवान् भूतभावनः प्रत्याह प्रहसन्वाण्या मेघह्रादगभीरया श्रीकृष्ण उवाच जन्मकर्माभिधानानि सन्ति मेऽङ्गसहस्रशः न शक्यन्तेऽनुसङ्ख्यातुमनन्तत्वान्ममापिः कश्चिद्रजांसि विममे पार्थिवान्युरुजन्मभिः गुणकर्माभिधानानि न मे जन्मानि कर्हिचित् कालत्रयोपपन्नानि जन्मकर्माणि मे नृप अनुक्रमन्तो नैवान्तं गच्छन्ति परमर्षयः तथाप्यद्यतनान्यङ्गशृणुष्व गदतो मम प्रार्थितस्तु विरिञ्चेन पुराहं धर्मगुप्तये भूमेर्भारायमाणानामसुराणां क्षयाय च अवतीर्णो यदुकुले गृह आनकदुन्दुभेः वदन्ति वासुदेवेति वसुदेवसुतेति मां कालनेमिर्हतः कंसः प्रलम्बाद्याश्च सद्विषः अयं च यवनो दग्धो राजंस्ते तिग्मचक्षुषा सोऽहं तवानुग्रहार्थं गुहामेतामुपागतः प्रार्थितः प्रचुरं पूर्वं त्वयाहं भक्तवत्सलः वरान् वृणीष्वराजर्षे सर्वान् कामान् ददामि ते मां प्रपन्नो जनः कश्चिन्न भूयोर्हति शोचितुम् श्रीशुक उवाच इत्युक्तस्तं प्रणम्याह मुचुकुन्दो मुदान्वितः ज्ञात्वा नारायणं देवं गर्गवाक्यमनुस्मरन् मुचुकुन्द उवाच विमोहितो यञ्जन ईशमायया त्वदीयया त्वान्न भजत्यनर्थदृक् सुखाय दुःखप्रभवेषु सज्जते गृहेषु योषित्पुरुषश्च वञ्चितः लब्ध्वा जनो दुर्लभमत्र मानुषं कथञ्चिदप्यङ्गमयत्नतो नघ पादाम्बुजन्ते न भजत्यसन्मतिर्गृहान्धकूपे पतितो यथा पशुः ममैष कालोजितनिष्फलो गतो राज्यश्रियोन्नद्धमदस्य भूपतेः मर्त्यात्मबुद्धेः सुतदारकोशेष्वासज्जमानस्य दुरन्तचिन्तया कलेवरेऽस्मिन् घटकुड्यसन्निभे निरूढमानो नरदेव इत्यहम् वृतो रथे भाष्वपदात्यनीकपैर्गां पर्यटं स्वामगणय्य दुर्मदः प्रमत्तमुच्चैरिति कृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसम्
त्वमप्रमत्तः सहसाभिपद्यसे क्षुल्ले लिहानो हिरिवाखुमन्तकृत् पुरा रथैर्हेम परिष्कृतैश्चरन्मतङ्गजैर्वा नरदेव संज्ञितः स एव कालेन दुरत्ययेन कलेवरो विट्कृमिभस्मसंज्ञितः निर्जित्यदिक्चक्रमभूतविग्रहोपरासनस्थः समराजवन्दितः गृहेषु मैथुन्यपरेषु योषितां क्रीडामृगः पूरुष ईश गीयते करोति कर्माणि तपस्सु निष्ठितो निवृत्तभोगस्तदपेक्षया ददत् पुनश्च भूयाय महीशराधसे प्रवृद्धतर्षो न सुखाय कल्पते भवापवर्गो भ्रमतो यदा भवेज्जनस्य तर्ह्यच्युतसत्समागमः सत्सङ्गमो यर्हि तदैव तद्गतौ परावरेशे त्वयि जायते मतिः मन्ये ममानुग्रह ईशते कृतो राज्यानुबन्धापगमो यदृच्छया यः प्रार्थ्यते साधुभिरेकचर्यया वनं विविक्षुद्भिरखण्डभूमिपैः न कामयेऽन्यन्तव पादसेवनादकिञ्चन प्रार्थ्यतमाद्वरं विभो आराध्यकस्त्वां ह्यपवर्गदं हरे वृणीत आर्यो वरमात्मबन्धनम् तस्माद्विसृज्याशिष ईश सर्वशो रजस्तमः सत्त्वगुणानुबन्धनाः निरञ्जनं निर्गुणमद्वयं परन्त्वाज्ञप्तिमात्रं पुरुषं व्रजाम्यहम् चिरमिह वृजिनार्तस्तप्यमानोऽनुतापैस् अवितृष उरुकृच्छ्रे लब्धशान्तिः कथञ्चित् शरणदसमुपेतस्त्वत्पदाब्जं परात्मन् अभयमृतमशोकं पाहि मापन्नमीश श्रीभगवानुवाच सार्वभौममहाराजमतिस्ते विमलोर्जिता वरैः प्रलोभितस्यापि न कामैर्विहता यतः प्रलोभितो वरैर्यत्त्वमप्रमादाय विद्धि तत् न धीर्मय्येकभक्तानामाशीर्भिर्भिद्यते क्वचित् ज्ञानिनामेकभक्तानां प्राणायामादिभिर्मनः न क्षीणवासनं राजन् दृश्यते क्वचिदुत्थितम् विचरस्व यथा कामं मय्यावेशितमानसः अस्त्वेव नित्यदा तुभ्यं भक्तिर्मय्यनपायिनी क्षत्रजन्मस्थितो जन्तूनवधीर्मृगयादिभिः समाहितस्तत्तपसा जह्यघं मामुपाश्रितः जन्मन्यनन्तरे राजन् सर्वभूतसुहृत्तमः भूत्वा द्विजवरस्त्वं वै मामुपेष्यसि केवलम्